ം പരമസുഖദം കേലം ജ്ഞാനമൂർത്തിഗനസദം തലക്ഷ്യം एकं नित्यं विमलमचलं सर्वधिसाक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरु अद्य सौरमानयुगादिः बङ्गदेशे सौरमानयुगादिः एव आचर्यते अनेकाः स्त्रीभक्ताः आगताः सन्ति ताः परमहंसाय श्रीशारदादेव्यै च प्रणामं कृत्वा ताभ्याम् आशिषः प्राप्नुवत्यः सन्ति बलरामगृहस्य मोहनगृहस्य च महिलाः बाग्बजारस्य ब्राह्मणी इतोपि अनेकाः महिलाः च आगताः सन्ति काश्चन स्वस्य अपत्यानि आनीतवत्यः सन्ति काश्चन भक्ताः परमहंसस्य पादाभ्यां कुङ्कुमं पुष्पं च अर्पयन्त्यः सन्ति उपदशवर्षदेशीये द्वे बालिके गायन्त्यौ स्तः तत्र पश्य कृष्णः सुलोचनः मुरलीधारी तत्रैव आयाता राधा हरे खेलामि अद्य त्वया साकं त्वमे मया निधुवने तदनन्तरम् इदं गीतं गायन्त्यौ स्तः हे मम रसने सदा श्रीदुर्गानामजप दुर्गमे श्रीदुर्गाया हरते अन्यः कः तारयति श्रीरामकृष्णः संज्ञया अत्यन्तम् उत्तममेव भगवतीविषयकं गायन्त्यौ स्तः बाग्बजारस्य ब्राह्मणी शिशुस्वभावीया परमहंसः संज्ञाद्वारा राखालम वदन नस्ती ताम गातुं वदे इति ब्राह्मणी गीतवती सर्वाहा स्त्री भक्ताहा अवतीर्य अधाहा गतवत्या मध्यानहा जाताहा अस्ति मास्टराधि कतिपय भक्ताहा परमहंसस्य समीपे उपविष्टाः सन्ति नरेन्द्रः प्रकोष्ठं प्रविष्टवान् परमहंसः वदति इव सः कोषात् निष्कासितखड्गः इव दृश्यते इदानीं नरेन्द्रः परमहंसस्य समीपे उपविश्य तेन श्रूयते इव स्त्रीविषये जुगुप्साजनकवचनं वदन्नस्ति नरेन्द्रः भगवत्साक्षात्काराय स्त्री महती विघ्नकारिणी परमहंसः तूष्णीकः अस्ति नरेन्द्रः पुनः वदन्नस्ति नरेन्द्रः मह्यं शान्तिः आवश्यकी भगवानपि मह्यं नावश्यकः परमहंसः नरेन्द्रं निर्निमेषं पश्यन्नस्ति तस्य मुखात् एकं वचनम् अपि न निःसरदस्ति तदा तदा नरेन्द्रः सत्यं ज्ञानमनन्तम् इति जपन्नस्ति